ं श्रीगुरुभ्यो नमः ॐ श्रीमात्रे नमः हरिः ॐनीलासरस्वतीस्तोत्रं घोररूपे महारावे सर्वशत्रुभयङ्करी भक्तेभ्यो देवी त्राहि मां शरणागतम् सुरासुरार्चिते देवी सिद्धगन्धर्वसेविते जाड्यपापहरे देवि त्राहिमां शरणागतम् जटाजूटसमायुक्ते लोलजिह्वान्तकारिणी द्रुतबुद्धिकरे देवी त्राहिमां शरणागतम् सौम्यक्रोधधरेरु चण्डरूपे नमोऽस्तु ते सृष्टिरूपे नमस्तुभ्यं त्राहिमां शरणागतम् जडानां जडतां हन्ति भक्तानां भक्तवत्सला मूढतां हरमे देवि त्राहिमां शरणागतम् ह्रूं करमये देवि बलिहोमप्रिये नमः उग्रतारे नमो नित्यम् त्राहि हिमां शरणागतम् बुद्धिं देहि यशो देहि कवित्वं देहि देवि मे मूढत्वं च त्राहि त्राहिमां शरणागतम् इन्द्रादिविलसद्वन्द्वन्दिते करुणामयि तारेतारथिनाथास्ये त्राहिमां शरणागतम् अष्टम्यां चतुर्दश्यां नवम्यां यः पठे षण्मासैस्सिद्धिमाप्नोति नात्र कार्याविचारणा मोक्षार्थी लभते मोक्षम धनार्थी लभते धनम् विद्यार्थी लभते विद्याम् सर् कव्याकरण आदिकं इदं स्तोत्रं पठेद्यस्तु सततम् श्रद्धयान्वितः तस्य शत्रुक्षयं याति महाप्रज्ञा प्रजायते पीडायां वापि संग्रामे जाड्ये दाने तथा भये य इदं पठति स्तोत्रं शुभं तस्य न संशयः इति प्रणम्यस्तुत्वाच योनिमुद्रां प्रदर्शयेत् इति श्रीनीलासरस्वतीस्तोत्रं सम्पूर्णं हरिः ॐ तत्सत्